अथ देव्याः कवचम्। ॐ अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातरो बीजम् दिग्बन्धा देवतास्तत्त्वम् श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचित् आख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुसुमाण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमम् नवमं सिन्धिदात्री च नवदुर्गाः प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रु मध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चित् अशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं न हि यस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते ये त्वां स्मरन्ति देवेशे रक्षसे तान्न संशयः प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव वरशुं पाशमेव च कुन्तायुधं त्रिशूलं च शाङ्गम् आयुधम् उत्तमं दैत्यानां देहनाशाय भक्तानाम् अभयाय च धारयन्त्यायुधानित्यं देवानां च हिताय वै नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनि प्राच्यां रक्षतु मामैन्द्री आग्नेयाम् अग्निदेवता दक्षिणेवतु वाराहि नैऋत्यां खड्गधारिणि प्रतीच्यां वारुणी रक्षे वायव्यां मृगवाहिनी उदिच्यां पातु कौमारी ऐशान्यां शूलधारिणि ऊर्ध्वं ब्रह्माणि मे रक्षेत् अधस्तान् वैष्णवी तथा एवं दश दिशो रक्षेत् चामुण्डा शववाहना जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखां उद्योतिनी रक्षेत् उमामूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षे यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी स्कन्धयोः खड्गिनी रक्षेत् बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलीषु च नखान् शूलेश्वरी रक्षेत्
कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेन् महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढ्रं गुदे गुदे महिषवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयो नारसिंही च पादपृष्ठे तु तैजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्थलवासिनी नखान्दंष्ट्राकराली च केशांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसा मांसान्यस्थि मेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालाम् अभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणी प्राणापानौ तथा व्यानम् उदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभन रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयु रक्षतु वाराहि धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रम् इन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानां सुपथा रक्षेन्मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यत् स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदम् एकं न गच्छेतु यदिच्छेत् शुभमात्मना कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजय सार्वकामिका यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परम् ऐश्वर्यम् अतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्य संग्रामेषु पराजिता त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानाम् अपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेद् वर्षशतं साग्रम् अपमृत्यु विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यन्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचरः खेचराश्चैव जलजाश्चोपदेशिका सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलः ग्रहभूतपिशाचाश्च यक्षगन्धर्व राक्षसः ब्रह्मराक्षसवेतालः कुष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मान्नोन्नतिर्भवेद् राज्ञस्तेजो वृद्धिकरं परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावत् भूमण्डलं धत्ते स शैल्वनकाननं तावत् तिष्ठति मेदिन्यां सन्तति पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते ओमिति देव्याः कवचं सम्पूर्णम् अथ अर्गला स्तोत्रम् ओमस्य श्री अर्गला स्तोत्र मंत्रस्य विष्णु ऋषि अनुष्टुप् छन्दः श्री महालक्ष्मी देवता श्री जगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगः ओम नमश्चण्डिकायै मार्कण्डेय उवाच ओम जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वते देवी कालरात्रि नमोस्तुते मधुकैटभविद्रावि विविधात्रि वरदे नमः रूपं देहि जयं देहि यशो देहि दिशो जय महिषासुरनिर्नाशि भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि दिशो जहि रक्तबीजवधे देवी चण्डमुण्ड विनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी रूपं देहि जयं देहि यशो देहि दिशो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि दुषो जहि अचिन्त्य रूपचरिते सर्वशत्रु विनाशिनी रूपं देहि जयं देहि यशो देहि दुषो जहि नतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि दुषो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी
रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सततं ये त्वामर्चयन्ति भक्तिदा रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यम् आरोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि द्विषतां नाशं विधेहि बलमुच्चकहि रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि देवी कल्याणं विधेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुरसुजो रत्न निकृष्ट चरणेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्ड दैत्यदर्पग्ने चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरि रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवी शश्वद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचलसुता नाथं संस्तुते परमेश्वरि रूपं देहि जयं देहि यशो देहि द्विषो जहि इन्द्राणीपति सद्भाव पूजिते परमेश्वरि रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी प्रचण्ड दोर्दण्ड दैत्यदर्प विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी भक्तजनोद्धाम दत्तानन्दोदयम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशती संख्यावरमाप्नोति सम्पदाम् ॐ इति देव्यार्गला स्तोत्रं सम्पूर्णम् अथ कीलकम् होमस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्ठुप् छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थं सप्तशती पाठाङ्गत्वेन जपे विनियोगः ॐ नमः चण्डिकायै मार्कण्डेय उवाच ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वम् एतद्विजानीयान् मन्त्राणाम् अभिकीलकं सोऽपि क्षेममाप्नोति सततं जाप्य तत्परा सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चित् अपि विद्यते विना जाप्य न सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्काम् इमां हर कृत्वा निमन्त्रयामास सर्वम् एवम् इदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकार स समाप्तेन च पुण्यस्य तां यथावन्नियन्त्रणा सोऽपि क्षेमम् अवाप्नोति सर्वम् एवं न संशयः कृष्णायां वा चतुर्दश्याम् कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विधायेनां नित्यं जपति संस्फुटं स सिद्धः स गणः तोऽपि गन्धर्वो जायते नर न चैवाप्यट तस्तस्य भयं क्वापि इह जायते नापमृत्युवशं याति मृतो मोक्षम् अवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नम् इदं प्रारभ्यते बुधे सौभाग्यादि च यत्किञ्चित् दृश्यते ललना जने तत्सर्वं तत्प्रसादेन तेन जाप्यम् इदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्य सम्पदा शत्रुहानि परो मोक्षः स्तूयते सा न किं जने ओमिति देव्यः कीलकस्तोत्रं सम्पूर्णम् अथ वेदोक्तं रात्रि सुक्तम् ॐ रात्रि इत्याद्यष्टस्य सुक्तस्य कुशिका शौभरो रात्रिर्वा भारद्वाजो ऋषिः रात्रिदेवता गायत्री छन्दः देवी महात्म्ये पाठे विनियोग ॐ रात्रि व्यख्यदायति पुरुत्रा देव्यक्षभिः विश्वा अधिश्रियोदिता पूर्वप्रामर्त्या निवतो देव्यन्वतः ज्योतिषा बाधते तमा निरुस्वसारमस्कृतोषधं दे व्यायति अपेदो हसते तमः सा नो अद्य यस्या वयं नीते यामन्निवक्ष्महे वृक्षेण वसतिं वया निग्रामासो अवीक्षता निपन्वन्तो निपक्षिणः निश्येनासश्चिदर्थिना यावया वृक्यं वृकं यवयस्तेन ऊर्म्य अथानः सुतरा भव उपमापेऽपि शत्तमः कृष्णं व्यक्तम् अस्थिता उषारिणेव यातय उपतेगा इवाकरं निश्वदयिता दिवः दुहितर्दिवः रात्रि स्तोमं न जिज्ञुषे
अथ तंत्रोक्तं रात्रि सूक्तम् ओम विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णुरतुलां तेजसः प्रभु ब्रह्मवाच त्वं स्वाहा त्वं सुधा त्वं हि वषट्कार स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अधर अर्धमात्रा स्थिता नित्यायानुच्चार्य विशेषता त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयेतद्धार्यते विश्वं त्वयेतत्सृज्यते जगत् त्वयेतत्पाल्यते देवी त्वं मत्स्यन्ते च सर्वदा विशिष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मय महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभागिनी कालरात्रि महारात्रि मोहनत्रिश्च दारुणा त्वं श्रीस्त्वम् ईश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोध लक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्ति क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिगायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमात्मामेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु तदसर्वाखिलात्मके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्सृष्टा जगत्पात्यति यो जगत्सोऽपि निद्रावशं नीतः कस्त्वं स्तोतुं ईश्वर विष्णु शरीरग्रहणम् अहम् ईशान एव च कारितास्ते यतो तस्त्वं कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावै स्वैरुदारैर्देवी संस्तुता मोहयितो दुराधर्षा वसुरो मधुकैटभौ प्रबुधं च जगत्स्वामी नियताम् अच्युतो लघुबोधश्च क्रीतामस्य हन्तुमेतुमासुरो इति श्री रात्रि सूक्तम् इति इति श्रीरात्रि सूक्तम् श्रीदेव्यथर्वशीर्षम् ओम सर्वे वै देवा देवी उपतस्थु काशी त्वं महादेवी इति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृति पुरुषात्मकं जगत् शून्यं च अहम अहम आनंदानंदो अहम विज्ञाना विज्ञाने अहम ब्रह्मा ब्रह्मणि वेदितव्ये अहम पंचभूतानि उपपंचभूतानि अहम अखिलं जगत् वेदोहम अहम अवेदोहम विद्याहम अविद्याहम अजाहम अनजाहम अधशूर्ध्वं च तिर्यक्चाहम अहम रुद्रे वसुभिश्चरामि अहम आदित्यर्कुत विश्वदेवै अहम मित्रा वरुणा भुवो बिभर्मि अहम इंद्राग्नि अहम अश्विना भुवो अहम सोमं त्वष्टारं पूषणं भगं ददामि अहम विष्णुम् उरुक्रमं ब्रह्माणम् उत प्रजापतिं दधामि अहं दधामि द्रविणं हविष्मते सुप्राप्यते यजमानाय सुन्वते अहं राष्ट्री संगमनि वसूनां चिकितुषी प्रथमा यज्ञयानाम् अहं सुवे पितरमस्य मूर्धन् मम योनिरप्स्वन्तः समुद्रे य एवं वेद स दैवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्ये महादेव्ये शिवायै सततं नमः न प्रकृत्यै भद्रायै नियतः प्रणतः स्मताम् तामाग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणं प्रपद्याम् अहे सुरान्नाशयित्रे ते नमः देवीं वाचम् अजनयन्त देवास्तां विश्वरूपा पशवो वदन्ति सा नो मन्द्रेशमूर्जं दुहानां धेनुर्वाग् अस्मान् उपसुष्टुतैतु कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीम् अदितिं दक्षदुहितां तरं नमामः पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदितिर्ह्यजनिष्ठ दक्ष या दुहिता तव तां देवान्वजायन्त भद्रा अमृतबन्धव कामो योनि कमला वज्रपाणि गुहा सा मातरिश्वा प्रमिन्द्र पुनर्गुहा सकला माया च पुरुषेषा विश्वम् आतादि विश्वम् आतादिविद्वम् एषात्मशक्ति एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्री महाविद्या य एवं वेद स शोकं तरति नमस्ते अस्तु भगवती मातरस्मात् पाहि सर्वतः तैषाष्टो वसवा सैषैकादश रुद्रा तैषा द्वादशादित्या तैषा विश्वे देवा सोमपाश्च सैषा यातु दाना असुरा रक्षांसि पिशाचा यक्षा सिद्धा सैषा सत्वरजस्तमासि सैषा ब्रह्म विष्णु अरुन्द्र ब्रह्म विष्णु रुद्र रूपिणी सैषा प्रजापति इंद्र मनवा सैषा ग्रह नक्षत्र ज्योतिषी कला काष्ठादि काल रूपिणी ताम अहम प्रणौमि नित्यं पापापहारिणीं देवीं मुक्ति प्रदायिनीं अनंतां विजयां शुद्धां शरण्यां शिवदां शिवां व्यधिकार संयुक्तं विधिहोत्र समन्वितम् अर्धेन्दुलासितं दिव्य बीजं
बीजं सर्वार्थ साधकम् एकाक्षरं ब्रह्म यतय शुद्ध चेतसा ध्यायन्ति परमानन्दमया ज्ञानां गुडाशय वाङ्माया ब्रह्मसुस्तस्मात् षष्ठं वक्त्रतमन्वितं सूर्यो वामश्रोत्रबिन्दु संयुक्तष्टात् नारायणेन सम्मिश्रो वायुश्चाधर युक्तता विच्छिन्नवाणपूर्ण स्यान्महदानन्ददायकः हृत्पुण्डरीकमध्यस्थं प्रातः सूर्यसमप्रभाम् पाशाङ्कुशधरां सौम्यां वरदाभयास्तकां त्रिनेत्रां रक्तवसनां भक्तकामधुगां भजे नमामि त्वां महादेवी महाभयविनाशिनीं महादुर्गा प्रशमनी महाकारुण्यरूपिणी यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननं नोपलभ्यते तस्मादुच्यते अजा एक एव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मात् उच्यते नैका अत एव उच्यते अज्ञेय अनंता लक्ष्या जैका नैकेति मंत्राणां मात्रिका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्य साक्षिणी यस्यापि परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचार विघातिनीं नमामि भवभीतुहं संसारार्णवतारिणीं इदम् अथर्वशीर्षं योदिते स पञ्चाथर्वशीर्ष जपफलमाप्नोति इदम् अथर्वशीर्षम् अज्ञात्वा योर्चां स्थापयति शतलक्षं प्रजप्त्वापि सोर्चा सिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरश्चर्या विधि स्मृता दशवारं पठेति अस्तु सद्यः पापैः प्रमुच्यते महादुर्गानि तरति महादेव्या प्रसादतः सा यम् अधियानुदिवसकृतं पापं नाश्यति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो भवति निशिते तुरीयसन्ध्यायां जप्त्वा वाक् सिद्धिर्भवति नूतनायां प्रतिमतां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमाश्विन्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति य एवं वेद इति उपनिषत् अथ नवार्णविधिः श्रीगणपतिर्जयति ओमस्य श्रीनवार्णमन्त्रस्य ब्रह्मा विष्णुरुद्रादिशयः गायत्री उष्णिक अनुष्टुप्छन्दांसि श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवता ऐं बीजं ह्रीं शक्ति क्लीं कीलकं श्रीमहाकाली महालक्ष्मी महासरस्वती प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः ब्रह्म विष्णु रुद्र ऋषिभ्यो नमः शिरसि गायत्री उष्णिक अनुष्टुप छंदोभ्यो नमः मुखे महाकाली महालक्ष्मी महासरस्वती देवताभ्यो नमः हृदि ऐं बीजाय नमः गुह्ये ह्रीं शक्तये नमः पादयोः क्लीं कीलकाय नमः नाभौ अथ करन्यासः ॐ ऐं अंगुष्ठाभ्यां नमः ॐ ह्रीं तर्जनीभ्यां नमः ॐ क्लीं मध्यमाभ्यां नमः ॐ चामुण्डायै अनामिकाभ्यां नमः ॐ विच्चे कनिष्ठिकाभ्यां नमः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे करतलकरपृष्ठाभ्यां नमः अथ हृदयादिन्यासः ॐ ऐं हृदयाय नमः ॐ ह्रीं शिरसे स्वाहा ॐ क्लीं शिखायै वषट् ॐ चामुण्डायै कवचाय हुं ॐ विच्चे नेत्रत्रयाय वौषट् ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे अस्त्राय फट् अथ अक्षरन्यासः ॐ ऐं नमः शिखायाम् ॐ ह्रीं नमः दक्षिणनेत्रे ॐ क्लीं नमः वामनेत्रे ॐ चां नमः दक्षिणकर्णे ॐ नमः वामकर्णे ॐ डां नमः दक्षिणनासापुटे ॐ यं नमः वामनासापुटे ॐ वीं नमः मुखे ॐ चैं नमः गुह्ये तदिन्यासः ॐ ऐं प्राच्यै नमः
ॐ ऐं आग्नेयै नमः। ॐ ह्रीं दक्षिणायै नमः। ॐ ह्रीं नैऋत्यै नमः। ॐ क्लीं प्रतीच्यै नमः। ॐ क्लीं वायव्यै नमः। ॐ चामुण्डायै उदिच्यै नमः। ॐ चामुण्डायै ऐशान्यै नमः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ऊर्ध्वायै नमः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे भूम्यै नमः। अथ ध्यानम् खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डिं शिरः शङ्खं सन्ददतिं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् अक्षस्त्रपरशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्म जलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च ददतिं हस्तैः प्रसन्नाननां सेवे सैरिमवर्दिनीम् इह महालक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनुसायकं हस्ताब्जे ददतिं घनान्तविलसच्चितांशुतुल्यप्रभां गौरी देहसमुद्भवा त्रिजगताम् आधारभूतां महा पूर्वामत्र सरस्वतीम् अनुभुजे शुम्भादिदैत्यार्दिनीम्। दशतिन्यासः प्रथममध्यमोत्तरचरित्राणां ब्रह्म विष्णु रुद्राऋषयः श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवता गायत्री उष्णिकनुष्टुभश्छन्दांसि नन्दा शाकम्भरी भीमः शक्तय रक्तदन्तिका दुर्गा भ्रामर्यो बीजानि अग्निवायु सूर्यास्तत्त्वानि ऋग्यजुसामवेदाध्यानानि सकलकामना सिद्धये श्रीमहाकाली महालक्ष्मी महासरस्वती देवता प्रीत्यर्थे जपे विनियोगः। ॐ खड्गिनी शूलिनी घोरागदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा अङ्गुष्ठाभ्यां नमः। ॐ शूलेन पायिनो देवी पाहि खड्गेन चाम्बिके घण्टासुनेन न पाहि चापज्यानि स्वनेन च तर्जनीभ्यां नमः। ॐ प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी मध्यमाभ्यां नमः। ॐ सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थगूढानि ते रक्षास्मास्तथा भुवम् अनामिकाभ्यां नमः। ॐ खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गिनी तैरस्मान् रक्ष सर्वतः कनिष्ठिकाभ्यां नमः। ॐ सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्रायिनो देवी दुर्गे देवी नमोस्तुते करतलकरपृष्ठाभ्यां नमः। ॐ खड्गिनी शूलिनी घोराहृदयाय नमः। ॐ शूलेन पायिनो देवी शरीरस्या स्वाहा। ॐ प्राच्यां रक्ष प्रतीच्यां च शिखायैव षट्। ॐ सौम्यानि यानि रूपाणि कवचाय ॐ खड्गशूलगदादीनि नेत्रत्रयाय वौषट्। ॐ सर्वस्वरूपे सर्वेशे अस्त्राय फट्। ध्यानं विद्युद्दाम समप्रभां निगपते स्कन्धस्थितां भीषणां कन्याभिकरवा लखेट विलसन्धस्ताविरासेवितां हस्ते चक्रगदासिखेट विशिखां शापं गुणं तर्जनीं बिभ्राणाम् अनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे दुर्गां त्रिनेत्रां भजे। ॐ श्री दुर्गायै नमः। अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः विनियोगः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री चन्दा नन्दा शक्ति रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्र जपे विनियोगः। ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डिं शिरः शङ्खं सन्ददतिं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत् स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमः चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच सावर्णी सूर्यतनयो यो मनुः कथ्यते अष्टमनिशामय तदुत्पत्तिं विस्तराद् गदतो मम महामायानुभावेन यथा मन्वन्तराधिप स बभूव महाभागः स
सावर्णिस्तनयोरवे स्वारोचिषेऽन्तरे पूर्वं चैत्रवंश समुद्भव सुरथो नाम राजा भूत्समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजापुत्राणि वौरसान् बभूव शत्रवो भूपः कोला विध्वंसिनस्तदा तस्य तैरभवद् युद्धमति प्रबलदण्डिना न्यूनैरपि सतैर्युद्धे कोला विध्वंसी भीर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैः दुर्बलस्य दुरात्मभिः कोशबलं चापहृतं तत्रापि स्वपुरे तथा ततो मृगया व्याजेन स्वाम्या स भूपति एकाकी हयमारुह्य जगाम गहनं वनं स तत्राश्रमम् अद्राक्षिद्विजवर्यस्य मेधस प्रशान्ताश्व श्वापदाकीर्णं मुनिशिष्योपशोभितम् तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे सोचिन्तयत् तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्भृत्यैः धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदा मम वैरिवशं यातः कान् भोगान् उपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् असम्यक् व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्चिता सोति दुःखेनाक्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यम् एकं ददर्श सः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्य वचस्तस्य भूपते प्रणयोदितं प्रत्युवाच सतं वैश्य प्रश्रयावनतो नृपं वैश्य उवाच समाधे नाम वैश्योऽहम् उत्पन्नो धनिनां कुले पुत्रदारे निरस्तश्च धनलोभाद् असाधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं वनम् अभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थिता किं नु तेषां गृहे क्षेमम् अक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किं नु मे सुता राजोवाच यैर्निरस्तो भवान् लुब्धे पुत्रदारादिभिर्धनैः तेषु किं भवता स्नेहम् अनुबध्नाति मानसं वैश्य उवाच एवम् एतन् यथा प्राह भवान् अस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः ये त्यज्य पितृस्नेहं धनुर्लुब्धैर्निराकृता पति स्वजनहार्दं च हार्दितेषु एव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत् प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनस्तेष्वप्रीतिषु निष्ठुरं मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ समाधे नाम वैश्योऽसौ स च पार्थिव सत्तम कृत्वा तु यो यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथा काश्चिच्चक्रतुर्वैश्य पार्थिवो राजोवाच भगवन् त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तद्दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमायं च निकृतः पुत्रैर्दारैर्वृत्यैस्तथोज्झितः स्वजनेन च सन्त्यक्तस्तेषु हार्दि तथाप्यति एवम् एष तथाहं च वप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किम् एतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानम् अस्ति समस्तस्य जन्तुर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्धा प्राणिनः केचित् रात्रावन्धास्तथा परे केचित् दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टय ज्ञानिनो मनुजः सत्यं किं तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादय ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यम् अन्यत् तथोभयोः ज्ञानेऽपि सति पश्येतान् पतङ्गाञ्छावचञ्चुषु कणमोक्षाद्धरितान् मोहात् पीड्यमानान् अपि क्षुधा मानुषा मनुज व्याघ्र साभिलाषः सुतान् प्रति
लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिता माया प्रभावेण संसारस्थितिकारिण तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पते महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगत् एतच्चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवान् का हि सा देवी महामायेति यां भवान् प्रवृत्ति कथमुत्पन्ना सा कर्मस्याश्च किं द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्त्वं ब्रह्मविदां वर ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वम् इदं ततं तथापि तत्समुत्पत्ति बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्य विधीयते योगनिद्रां यदा विष्णु जगत्येकार्णवीकृते आस्तिर्य शेषम् अभजत् कल्पान्ते भगवान् प्रभु तदा द्वावसुरो घोरो विख्यातो मधुकैटभो विष्णुकर्णमलोद्भूतो हन्तुं ब्रह्माणम् उद्यतो स नाभिकमले विष्णु स्थितो ब्रह्मा प्रजापति दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टाव योगनिद्रां ताम् एकाग्रहृदयस्थिता विबोधनार्थाय हरिनेत्रकृतालया विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णु अतुलां तेजसः प्रभुः त्वं स्वाहा ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वमेव षट्कार स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या ज्ञानोच्चार्य विशेषता त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयेतद्धार्यते विश्वं त्वयेतत्सृज्यते जगत् त्वयेतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने कथा संहृतिरूपान्ते जगतोऽस्य जगन्मयी महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रि महारात्रि मोहरात्रिश्च दारुणा त्वं श्रीस्त्वं ईश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सदतद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत् स्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुम् इहेश्वर विष्णु शरीरग्रहणम् अहम् ईशान एव च कारितास्ते यतो तस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वयं उदारे देवी संस्तुता मोहयैतौ दुराधर्षा वसुरो मधुकैटभो प्रबोधं च जगत्स्वामी नियताम् अच्युतो लघु बोधश्च क्रियताम् अस्य हन्तुम् एतो महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णु प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहुरितेभ्यस्तथोरथ निर्गम्य दर्शने तस्थो ब्रह्मणो व्यक्तजन्मनः उत्तस्थो च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवेः शयनात् ततः स ददृशे चतो मधुकैटभो दौरात्मा नावति वीर्यपराक्रमो क्रोधरक्तिक्षणावत्तुम् ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यति बलोन्मत्तो महामाया विमोहितो उक्तवन्तो वरोस्मत्तो व्रियताम् इति केशवं श्रीभगवान् उवाच भवेतामद्य मे तुष्टो मम वध्यावुभावपि किमन्येन वरेणात्र एतावद्धिवृतं मम ऋषिरुवाच वञ्चिताभ्याम् इति तदा सर्वम् आपोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जयिन यत्रोर्विसलिलेन परिप्लुतः ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदावृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयोः एवम् एषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावम् अस्या देव्यास्तु भूयः शृणु वदामि ते
ऐं ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः।